हरि ओम नमस्ते। मम नाम रमादेवी। अहं JGRV कल्याणनगरशालायां संस्कृताध्यापिका तथा कोकलास्टिक् HOD मध्ये कार्यं करोमि। अहं ह्यः मम कृते अस्माकं माताज्याः उक्तवन्तः अस्माकं छात्राणां स्वीकृत्य तत्र सुरभारती मध्ये गमनीयमिति। तस्मिन् समये अहं चिन्तितं किमर्थम् अहम् आगमिष्यामि, किन्तु वयं 4 अध्यापकाः अन्ये छात्राः स्वीकृत्य अत्र आगतवन्तः। पूर्वं 20 वर्षात् पूर्वम् अहम् अत्र सुरभारती मध्ये आगतवती। तस्मिन् समये एतादृश परिवर्तनं नासीत्। इदानीम् अतीव परिवर्तनं जातम् अस्माकं सुरभारती मध्ये। अहम् अतीव इष्टं किमिति चेत् एतद् एकं संस्कृतप्रस्थानमिति, तदर्थमेव अस्माकं छात्राः अत्र आगत्य एतद् वैकुण्ठ एकादशी दिने एव अत्र आगच्छति चेत् तद् अस्माकं सौभाग्यमेव भवामि इति अहं चिन्तयामि। तत् अन्य कोऽपि अध्यापकः एतादृश सौभाग्यं न अद्यदिने न प्राप्तं। वयं 4 जनाः एतादृश अस्माकं छात्राणाम् एतद् सौभाग्यं प्राप्तम्। अत्र आगत्य अस्माकं श्रीनिवास गुरुजी, अस्माकं गायत्री माताजी, डॉक्टर महादेवन गुरुजी अपि अनेक अस्माकं भारतीयसंस्कारम्, अस्माकं इण्डियन् नालेज् सिस्टम्, अस्माकं पुराणम् अधिकृत्य अनेककार्याणि उक्तवन्तः। एतत् सर्वम् अस्माकं छात्राणां कृते अतीव उपयोगं, भाविकाले अपि अतीव उपयोगं कर्तुम् इति अहं चिन्तयामि। अनन्तरम् अस्माकम् अत्र भोजनालये अपि वयम् अतीव रुचिकरभोजनं तदपि वयं सर्वे खादितवन्तः। तद् अस्माकम् अन्नपूर्णादेव्याः तद् अनुग्रहमेव एतद्दिने एतत् सर्वम् अस्माकं कृते प्राप्तवन्तः। तत्र अतीव मनोहरकार्याणि कृतवन्तः। अत्र सुरभारती मध्ये उक्तवन्तः। सर्वेषां कृते अस्माकं JGRV परिवारस्य नामधेयेन धन्यवादं समर्पयामि।